पुरुष सूक्तम हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिं सर्वतस्पृतवात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्य मृतं देवे त्रिपादूर्ध्व उदैत्पुरुखः पादोस्येहा भवत्पुनः ततो विख्वं व्यक्रामस्ताशन नशने अभि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः संभृतं प्रेखदाज्यं पशुस्ताश्चकरे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्वहूतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो ह जग्निरे तस्माद्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋघजश्च ये यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उचियेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यांशूदरो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिशृणोदियौः समावर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्म इद्मः शरद्धविः सप्तास्यासन्परिध्यस्त्रीः सप्तसमिधः कृताः देवा यद्यज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः इति पुरुषोक्तं सम्पूर्णम्।